प्रशान्ताशेषविघ्नाय दर्पसर्पापसर्पणात् सत्यामृतनिधानाय स्वप्रकाशविकासिने संसारव्यतिरेकाय हृतोत्सेकाय चेतसः प्रशमामृतसेकाय विवेकाय नमो नमः। अस्तु, अस्माभिः 7 श्लोकाः पठिताः, इदानीम् 8मः श्लोकः। अत्र एतावत्पर्यन्तम् अयं विषयः उक्तः यत् कुलस्य यदि मूलम् अन्विष्यते इत्युक्ते यतः तत् कुलम् आरब्धम् अथवा यस्मात् जनात् कुलस्य आरम्भः जातः तावत्पर्यन्तं यदि अन्वेषणं कृत्वा गम्यते तर्हि तत्र वयं किं प्राप्नुमः इत्युक्ते पङ्कमेव प्राप्नुमः। यथा कमलस्य मूलं यदि अन्विष्य गच्छामः, कमलस्य मूलं कुत्र संलग्नं कुत्र अस्ति इति यदि पश्यामः तर्हि तत् पङ्केन सह संलग्नं दृश्यते। तद्वदेव कुलस्य मूलं यदि वयं पश्यामः तर्हि तत् दोषेण संलग्नम् एव दृश्यते। अत्र पङ्कः अत्र दोषः एव इत्युक्ते कुले यः दोषः भवितुमर्हति सः दोषः एव अत्र पङ्कः इति तावत्पर्यन्तम् अस्माभिः गतकक्षायां पठितम्। अनन्तरं यथा जात्यतुरङ्गस्य न शक्यज्जात्यमुच्यते तथा गुणवतः सूनुः निर्गुणस्तत्कुलोद्भवः। तत्र जात्यतुरङ्गः, जात्यतुरङ्गः इत्युक्ते उत्तमजातौ उत्पन्नः तुरङ्गः। तुरङ्गः इत्युक्ते अश्वः इत्यर्थः। उत्तमजातौ उत्पन्नः अश्वः अत्र जात्यतुरङ्गः इति शब्देन उक्तः। सः यथा जात्यतुरङ्गस्य न शक्यज्जात्यमुच्यते, अत्र शब्दः अस्पष्टः अस्ति। शब्दः अस्पष्टः इत्युक्ते किमपि एकम् अक्षरं तत्र मध्ये त्यक्तम् इति भाति, अथवा तत्र किमपि एकम् अक्षरं योजनीयमिति वा। न शक्यज्जात्यमुच्यते, तत्र 8 अक्षराणि तु भवन्ति एव, तदर्थमेव तत्र प्रश्नार्थकचिह्नं दत्तम्। इत्युक्ते कदाचित् अन्यस्मिन् पाठे भिन्नशब्दः स्यात् अथवा कदाचित् समीचीनः शब्दः स्यात्, अतः वास्तविकं पदम् अत्र किम् अस्ति इति अज्ञात्वा एतस्य अर्थः अपि वक्तुं न शक्यते। इत्युक्ते शब्दस्य साक्षात् अर्थः वक्तुं न शक्यते, किन्तु अत्र भावः एषः अस्ति। अश्वस्य जातौ उत्पन्नः कश्चित्, जात्यः अश्वः एव कश्चन भवति, किन्तु वयं उत्तमकुले उत्पन्नः कश्चित् उत्तमः एव भवति इति वक्तुं न शक्नुमः इति। एषः एव वस्तुतः जातिः अपि च गुणः इत्येतयोर्मध्ये विद्यमानः भेदः। जातिः इत्युक्ते इदानीं काचित् जातिः अस्ति चेत् तस्यां जातौ उत्पन्नः अपि तज्जातीयकः एव भवति। उदाहरणार्थं कश्चित् शुनकः अस्ति चेत् शुनकस्य जातौ उत्पन्नः यः कोऽपि भवतु सः शुनकः एव भवति। इत्युक्ते तत्र गुणं वयं न पश्यामः। शुनकत्वमिति या जातिः अस्ति सा जातिः सर्वत्र भवितुमर्हति। इत्युक्ते कश्चित् शुनकः भषणं न करोति, तथापि वयं शुनकः इत्येव वक्तुं शक्नुमः। तथैव अश्वस्य कुले जातः कश्चन, अश्वस्य कुले सः जायते चेत् वयम् अश्वः इति वक्तुं शक्नुमः। सः अश्वः कदाचित् न धावेत्, धावनम् इति तस्मिन् विद्यमानः स्वभावः। वयं यदा जातिः इति वदामः तदानीं स्वभावेन कोऽपि सम्बन्धः नास्ति, किन्तु कुलस्य विषये तथा नास्ति इति अत्र वदन्नस्ति। कश्चित् कुलीनः भवति इत्युक्ते उत्तमकुले गुणवान् कश्चित् भवति,
तथा गुणवतः सूनुः निर्गुणः तत्कुलोद्भवः। कश्चित् गुणवान् भवति चेत् तस्य सूनुः इत्युक्ते तस्य पुत्रः तत्कुलोद्भवः तस्य सूनुः तस्मिन्नेव कुले जातः चेदपि तस्य सूनुः निर्गुणः भवितुमर्हति। अतः पिता गुणवान् इति कृत्वा तस्य पुत्रः अपि गुणवान् इत्येवं भवेदेव इति नियमः नास्ति। सः निर्गुणः अपि भवितुमर्हति, समानकुले उत्पन्नः अपि इति एतस्य श्लोकस्य तात्पर्यम्। इत्युक्ते एतस्य कथनस्य तात्पर्यं किम् इत्युक्ते गुणवत्वम् इति जन्मना निर्धारितं न भवति, तत्तु स्वस्य आचरणेन निर्धारितं भवति इति अत्र कथनस्य तात्पर्यम्। अतः केवलम् उत्तमकुले जातः इत्येतावता सः गुणवान् इति वक्तुं न शक्यते, सः निर्गुणोऽपि भवितुमर्हति। अनन्तरम् एकश्चेत् पूर्वपुरुषः कुले यज्वा बहुश्रुतः अपरः पापकृन्मूर्खः कुलं कस्यानुवर्तताम्। इत्युक्ते एषः कस्मिन् कुले जातः इति यदा चिन्तयन्ति जनाः तदानीं तस्मिन् कुले कश्चित् पूर्वपुरुषः इत्युक्ते तस्मिन् कुले पूर्वं जातः कश्चित् पुरुषः सः यज्वा तथैव बहुश्रुतः। यज्वा इत्युक्ते यागादिकं कृतवान्, यागं यः करोति सः यज्वा, यज्वा यज्वानौ यज्वानः इति यज्वन् इति शब्दः। तथैव बहुश्रुतः, बहुश्रुतः इत्युक्ते बहूनि शास्त्राणि अधीतवान् इति। अत्र श्रुतम् इति शब्दस्य शास्त्रम् इत्यर्थः। बहूनि श्रुतानि यस्य सः इत्युक्ते यस्य बहूनि शास्त्राणि सन्ति सः इति। यस्य बहूनि शास्त्राणि सन्ति इत्युक्ते यः बहूनि शास्त्राणि अधीतवान् सः। तर्हि यः बहूनां शास्त्राणां वेत्ता अस्ति सः बहुश्रुतः, विद्वान् इत्यर्थः। तात्पर्यं स्वीकुर्मः चेत् विद्वान् पण्डितः इति। तादृशः कश्चित् पूर्वपुरुषः एकस्मिन् कुले आसीत्, तस्मिन्नेव कुले अपरः कश्चित् मूर्खः तथैव पापकृत्, सः मूर्खोऽपि अस्ति पापकृत् अपि अस्ति। पापं करोति इति पापकृत्, पापं यः आचरति सः। इदानीम् एतयोर्मध्ये इदानीं विद्यमानः यः अस्ति सः किं कुलीनः इत्युक्ते बहुश्रुतः यः अस्ति तत् कुलीनः इति वक्तव्यं वा अथवा पापकृत् यः अस्ति तत् कुलीनः इति वक्तव्यं वा? कुलं कस्य अनुवर्तताम् इति अत्र प्रश्नः क्रियते। इत्युक्ते पूर्वस्मिन् श्लोके किम् उक्तम्? गुणवत्वम् इत्येतत् जन्मना न निश्चीयते, अपि तु तस्य आचरणेन तस्य स्वभावेन निश्चीयते। उत्तमकुले जातः अपि कश्चित् निर्गुणः भवितुमर्हति इति पूर्वस्मिन् श्लोके उक्तम्। अस्मिन् श्लोके इदानीं किमुच्यते? एकस्मिन्नेव कुले कश्चित् विद्वान् तथैव यज्वा। अत्र यज्वा इति यदुक्तं, यज्वा इत्यस्य यागं यः कृतवान् सः इत्यर्थः। यागः इति अत्र धार्मिककार्यस्य प्रतिनिधिरूपेण, धार्मिककार्यं यत्किमपि भवितुमर्हति। तत्र कदाचित् दानमपि भवितुमर्हति, तपः भवितुमर्हति, एवं धार्मिककार्याणि बहुविधानि भवितुमर्हन्ति। तेषां प्रतिनिधिरूपेण यागः इति। किमर्थमित्युक्ते प्राचीनकाले यागे एते सर्वेपि अंशाः भवन्ति स्म। तत्र दानमपि यागस्य अङ्गत्वेन भवति स्म। कश्चन यागः करणीयः चेत् तत्र बहुभ्यः बहूनां वस्तूनां दानं करणीयम् आसीत्। तेन कारणेन दानमपि यागे अन्तर्भवति। इतोपि बहवः धार्मिकाः विषयाः, धार्मिकाः अंशाः यागस्य अङ्गत्वेन भवन्ति स्म। तेन कारणेन यज्वा इत्युक्ते अतीव धार्मिकः इति तात्पर्यम्। अतः एकः तादृशः अस्ति, अपरः मूर्खः अस्ति एकस्मिन्नेव कुले। तर्हि एतत् कस्य कुलम् इति स्वीकरणीयम् इति अत्र प्रश्नः उत्थाप्यते।
प्रश्नस्य तात्पर्यं किम् इत्युक्ते एतेन कारणेन वयं कुलं दृष्ट्वा अथवा एतस्मिन् कुले अहं जातः एतस्मिन् कुले एषः जातः इत्येतदाधारेण तस्य योग्यतां निश्चेतुं न शक्नुमः इत्येव अत्र यद्यपि प्रश्नरूपेण अस्ति तथापि एतस्य तात्पर्यं कुलं दृष्ट्वा कस्यचित् योग्यतां वयं निश्चेतुं न शक्नुमः इत्येव तात्पर्यम्। अनन्तरं लोके कुलं कुलं तावत् यावत् पूर्वसमन्वयः गुणप्रभावे विच्छिन्ने समाप्तं सकलं कुलम्। लोके कुलं कुलं तावत् यावत् पूर्वसमन्वयः तत्र कुलं कुलम् इति लोके यदुच्यते तत् तस्य महत्त्वं कदा पर्यन्तम् अस्ति। उदाहरणार्थं एतस्य महापुरुषस्य कुलम् एतत् इति कदा पर्यन्तं वक्तुं शक्यते इत्युक्ते यावत् पर्यन्तं पूर्वसमन्वयः भवति। इत्युक्ते यस्य नाम्ना कुलस्य निर्देशः क्रियते इत्युक्ते एतस्य महापुरुषस्य एतत् कुलम् इति यस्य महापुरुषस्य नाम्ना कुलस्य निर्देशः क्रियते तस्मिन् महापुरुषे विद्यमानाः गुणाः अत्रापि सन्ति चेत् तदा एव तस्य कुलम् एतत् इति वक्तव्यम्। अतः कुलस्य महत्त्वं तावत्पर्यन्तमेव भवति यावत्पर्यन्तं पूर्वसमन्वयः। समन्वयः इत्युक्ते पूर्वः यः महापुरुषः आसीत् तत् समानगुणाः अत्र सन्ति चेत् तेन सह समन्वयः एतस्यापि पुरुषस्य अस्ति चेत् अत्र पुरुषः इत्युक्ते स्त्री अपि भवितुमर्हति। पुरुषः इति शब्दस्य अत्र यः कोऽपि जीवः वेदान्ते तु पुरुषः इति शब्दस्य यः कोऽपि जीवः इत्यर्थे प्रयोगः क्रियते। अतः आहत्य तत्र मूलपुरुषः यः अस्ति तेन सह गुणसाम्यम् एतस्य अस्ति चेत् तावत्पर्यन्तमेव वयम् एषः तत्कुलीनः इति वक्तुं शक्यते। गुणप्रभावे विच्छिन्ने समाप्तं सकलं कुलम्। गुणप्रभावः विच्छिन्नः चेत् इत्युक्ते पूर्वपुरुषे विद्यमानाः गुणाः अस्मिन् न सन्ति चेत् तर्हि समाप्तं सकलं कुलम्। ततः परं तस्य कुले जातः एषः इति कथने किमपि औचित्यं नास्ति इति। तत्र रघुवंशम् इति कालिदासस्य यत् काव्यमस्ति तत्र दिलीपमारभ्य तस्मिन् काव्ये दिलीपमारभ्य तस्मिन् वंशे जातानां राज्ञां वर्णनं कृतं। तत्रान्ते अग्निवर्णः इति अन्तिमः राजा तत्र वर्णितः अन्तिमः राजा अग्निवर्णः इति। तावत्पर्यन्तमपि तत्र प्रायः 21 सन्ततयः 21 सन्ततीनां तत्र वर्णनं कृतं। तत्र तस्मिन् वंशे विद्यमानाः सर्वेपि कीदृशाः आसन् इति तत्र आरम्भे वदति। तत्र कैश्चित् श्लोकैः 5-6 वा श्लोकैः तत्र वर्णनं कृतम्। आजन्मशुद्धानाम् आफलोदयकर्मणाम् आसमुद्रक्षितीशानाम् आनाकरथवर्त्मनां यथाविधिहुताग्नीनाम् इत्येवं रीत्या ते कीदृशाः इति। एते गुणाः तेषु सर्वेष्वपि आसन् इति। तत्र इदानीं दिलीपः सूर्यवंशीयः अथवा दिलीपः काकुत्स्थवंशीयः अथवा रामः रघुवंशीयः इति यदा तत्र उच्यते तदानीं तेषु पूर्वपुरुषेषु विद्यमानाः सर्वेपि गुणाः एतेष्वपि आसन्। तत्र रघुवंशम् इति यदा उच्यते तदा रघोः ये गुणाः आसन् ते गुणाः रामे अपि आसन्। कदाचित् इतोपि उत्कृष्टतया एव आसन्। तथैव लवकुशयोः अपि ते गुणाः आसन्। इत्येवं रीत्या तस्मिन् वंशे विद्यमानानां सर्वेषामपि ते गुणाः आसन् इति कारणेन ते सर्वे रघुवंशीयाः इति कथने औचित्यं भवति। तदेव अत्रापि उच्यते। कुलम् इति वयं पूर्वसमन्वयः यावत्पर्यन्तं भवति तावत्पर्यन्तमेव वक्तुं शक्नुमः। पूर्वपुरुषे विद्यमानाः गुणाः अस्मिन् न सन्ति चेत् तस्य गुणस्य प्रभावः विच्छिन्नः चेत् समाप्तं सकलं कुलम् इति। अनन्तरं कुल अभिमानः कस्तेषां जघन्यस्थानजन्मनां कुलकूलङ्कषा येषां जनन्योनिम्नगाः स्त्रियः
अहम् एतदेव उक्तवान् आसम् गतकक्ष्यायां। तत्र अहम् उक्तवान् खलु महिलाः बह्व्यः सन्ति, अतः सर्वमपि अहमिदानीं न वदामि इति। किन्तु इदानीं मया वक्तव्यमेव अत्र, यतोहि क्षेमेन्द्रेण उक्तमस्ति। कुलाभिमानः कस्तेषां जघन्यस्थानजन्मनाम्। एते मम एतत् कुलम् इति ये कथयन्ति, तेषां कः एषः कुलाभिमानः? कः इत्युक्ते एतेषां कीदृशः एषः कुलाभिमानः? किमर्थम् एते कुलविषये अभिमानं दर्शयन्ति? किमर्थम् वस्तुतः एते कीदृशाः इत्युक्ते जघन्यस्थानजन्मानः। जघन्यम् इत्युक्ते नीचम् इत्यर्थः। जघन्यः नीचः, जघन्यस्थानम् इत्युक्ते नीचस्थानम् इति। इत्युक्ते वस्तुतः एते अतीव नीचकुले जाताः भवन्ति। इत्युक्ते एतेषां जन्मनः मूलम् अतीव विकृतं भवति। तादृशे जघन्यस्थाने जन्म प्राप्तवताम् एतेषां किमर्थं कुलाभिमानः? अपि च कुलकूलङ्कषा येषां जनन्यो निम्नगाः स्त्रियः। अत्र एतेषां कुले याः स्त्रियः पूर्वम् आसन् ताः निम्नगाः। अत्र निम्नगा इति शब्दस्य वस्तुतः नदी इत्यपि अर्थः अस्ति। अत्र स्त्रियाः विषये यदा उच्यते तदानीं निम्नगा इत्युक्ते यस्याः स्त्रियः अधःपतनं जातं तादृशी स्त्री इत्यर्थः। नद्याः कृते निम्नगा इति एकः पर्यायवाचकः शब्दः। तत्सम्बद्धतया एव अत्र कुलकूलङ्कषा इति शब्दः अपि प्रयुक्तः। तत्र नदी कूलङ्कषा भवति। कूलङ्कषा इत्युक्ते कूलं कषति। कूलं कषति इत्युक्ते तत्र किमुच्यते, तत्र कूले विद्यमानां मृत्तिकां स्वेन सह नयति। इत्युक्ते कूलेन सह घर्षणं करोति, कदाचित् कूलस्य नाशं करोति। कूलम् इत्युक्ते तीरम् इत्यर्थः। नद्याः कूलम् इत्युक्ते नद्याः तीरम्। तीरे विकृतिं जनयति कदाचित्, तीरे विद्यमानं मृत्तिकाम् अपनयति। एतदेव कूलं कषति इत्यस्य अर्थः। यथा निम्नगा कूलं कषति तथैव एताः स्त्रियः अपि, निम्नगाः स्त्रियः अपि कुलरूपं कूलं कषन्ति। अत्र एतासां निम्नगानां स्त्रीणां कूलं किं, तीरं किम् इत्युक्ते कुलमेव। तादृशं कुलम् एताः कषन्ति। अतः कुलकूलङ्कषाः याः स्त्रियः सन्ति ताः स्त्रियः एतेषां जनन्यः। जनन्यः इत्युक्ते साक्षात् मातरः इत्येव न, पितामह्यः प्रपितामह्यः इत्येवं रीत्या यावदपि वयं पृष्ठतः गन्तुं शक्नुमः। एवञ्च एतेषां जनन्यः पितामह्यो वा एतादृश्यः भवितुमर्हन्ति, निम्नगाः अधःपतिताः भवितुमर्हन्ति। तथापि एते कुलम् इति अभिमानं प्राप्नुवन्ति इति वदति। कुलीनस्य नवदारिद्र्यलज्जया किं कुलीनाग्रे याञ्चा दैन्यप्रलापिनः। याञ्चा न, याज्ञा। याज्ञा इत्युक्ते याचना इत्यर्थः। तत्र नूतनः इत्यस्मिन् अर्थे नूत्नः इत्यपि शब्दः अस्ति, तथैव याचना इत्यस्मिन् अर्थे याज्ञा इति। चकारानन्तरं ञकारः, तयोः तत्र संयोगः अस्ति। कुलीनस्य नवदारिद्र्यलज्जया, नवदारिद्र्यलज्जया कुलीनस्य
तत्र कुलीनशब्दः वारद्वयं प्रयुक्तः, किन्तु अर्थः भिन्नः। कुलीनः इति एकस्य कुलीनशब्दस्य अर्थः उत्तमकुले जातः इति। द्वितीयकुलीनशब्दस्य अर्थः भूमौ सङ्गतः। कू इति शब्दस्य भूमिः इत्यपि अर्थः अस्ति। तत्र भूमेः पर्यायवाचकाः शब्दाः अमरकोशे प्रायः 20 उक्ताः। तेषु कू इत्यपि एकं पदम्। कू इति शब्दस्य कुत्सितम् असमीचीनम् इत्यर्थोऽपि प्रसिद्धः एव, किन्तु कू इत्यस्य भूमिः इत्यपि अर्थः अस्ति। अत्र भूमिः इत्यस्मिन् अर्थे प्रयोगः कृतः कू इत्यस्य। तत्र लीनः इत्युक्ते यः भूमिं प्रति गतः। जनाः सामान्यतः कुलीनाः कदा भवन्ति? अत्र कुलीनः इति भूमौ भूम्या सङ्गतः इत्यस्य अर्थः अस्ति यस्य सम्पूर्णतया अभिमानः गतः अथवा यस्य अहङ्कारः गतः, यः अतीव दीनः, तादृशम् उद्दिश्य कुलीनः इति शब्दस्य प्रयोगः क्रियते। इत्युक्ते मृत्तिकया सह तस्य किं मेलनं जातम् इत्युक्ते तस्य सर्वस्वमपि अपगतम्, अत्यन्तं दीनः सः सञ्जातः इति अस्मिन् अर्थे। कश्चित् उत्तमकुले जातः, तस्य विषये वदन्नस्ति नवदारिद्र्यलज्जया। इदानीं तेन दारिद्र्यं प्राप्तं, नूतनतया तेन दारिद्र्यं प्राप्तं केनापि कारणेन। यद्यपि उत्तमे कुले जातः, आढ्ये कुले जातः, धनिकानां कुले जातः, तथापि इदानीं तेन दारिद्र्यं प्राप्तं। तेन लज्जितः सः कुलीनः इत्युक्ते भूमौ लीनः इत्युक्ते अतीव दीनः सञ्जातः। तादृशस्य याज्ञादैन्यप्रलापिनः, दारिद्र्यकारणेन सः याज्ञया दैन्येन च प्रलापी भवति। प्रलापी इत्युक्ते यः प्रलपति सः प्रलापी इत्युक्ते यः दुःखं प्रकटयति, यः शोकं प्रकटयति, तादृशः। किमर्थं प्रलपति? याज्ञया दैन्येन च। याज्ञा इत्युक्ते याचना इत्यर्थः। इदानीं तेन दारिद्र्यं प्राप्तम् इति कारणेन सः याचनां करोति, तथैव दीनोऽपि अस्ति। अतः याज्ञया दैन्येन च सः प्रलपति, अतः याज्ञादैन्यः प्रलापी। तादृशस्य तस्य किं कुलेन आकुलीनाग्रे, आकुलीनाग्रे सति इति तत्र सतिसप्तम्यर्थे एषः प्रयोगः। तत्र सति इति प्रयोगः न कृतः, अथवा सप्तमी विभक्तौ अन्यः कोऽपि प्रयोगः न कृतः, किन्तु आकुलीनाग्रः सः सञ्जातः। आकुलः इत्युक्ते चिन्ता, आकुलत्वम् इत्युक्ते चिन्ता, आकुलः इत्युक्ते चिन्ताक्रान्तः। अत्र आकुलीनाग्रे इति शब्दः प्रयुक्तः। आकुलीनाग्रे इत्युक्ते तत्र अग्रशब्दस्य कदाचित् भविष्यत् इत्यर्थोऽपि स्वीकर्तुं शक्यते। अहं पूर्वमेव यथा उक्तवान्, केषाञ्चन शब्दानाम् अत्र अर्थः ऊहनीयः भवति, सन्दर्भवशात् एवम् अर्थः भवितुमर्हति इत्यत्र। भविष्यद्विषये चिन्तां कुर्वतः तस्य इति तात्पर्यम् अत्र स्वीकर्तुं शक्यते। तादृशस्य तस्य किं कुलेन इत्युक्ते यस्मिन् कुले सः जातः तेन कुलेन तस्य किं प्रयोजनम् इति। एतस्य श्लोकस्य अयं भावः
यत् तेन कस्मिन्नपि वा कुले जन्म प्राप्तं स्यात्, यस्मिन् कुले तेन जातं, यस्मिन् कुले तेन जन्म प्राप्तं, तत् यद्यपि धनिककुलं, तथापि इदानीं यदि सः दारिद्र्यं प्राप्नोति, तेन याचना एव करणीया, तेन दैन्यमेव प्रदर्श्यते। तादृशस्य तस्य, अपि च भविष्यद्विषये सः चिन्तामपि करोति, तादृशस्य तस्य कुलेन किं प्रयोजनम् इत्युक्ते कुलस्य महत्त्वं तावदेव इत्येव एतेन श्लोकेनापि वदति। अनन्तरं गुणवत्कुलजातोऽपि निर्गुणः केन पूज्यते, दोग्ध्री कुलोद्भवाधेनुः वन्ध्या कस्योपयुज्यते। गुणवत्कुलजातोऽपि, गुणवती कुले जातः अपि कश्चित् निर्गुणः चेत् केन पूज्यते इत्युक्ते न केनापि पूज्यते इति तात्पर्यम्। तस्मिन् गुणः अस्ति चेदेव अन्ये सर्वे तं पूजयन्ति। कथम् इति चेत् दोग्ध्री कुलोद्भवाधेनुः, दोग्ध्री इत्युक्ते या धेनुः यथेष्टं दुग्धं ददाति सा धेनुः दोग्ध्री इत्युच्यते। तादृशीनां दोग्ध्रीणां कुले उद्भवा इत्युक्ते उत्पन्ना जाता काचित् धेनुः, किन्तु सा स्वयं वन्ध्या अस्ति। सा धेनुः स्वयं वन्ध्या अस्ति, किन्तु दोग्ध्रीणां धेनूनां कुले जाता अस्ति। इत्युक्ते तस्याः धेनोः मातुः माता इत्येवं ताः सर्वाः दोग्ध्र्यः, किन्तु तादृशीनां धेनूनां कुले जातापि एषा धेनुः वन्ध्या अस्ति चेत् सा कस्य उपयुज्यते, कस्य उपयुज्यते इत्युक्ते कस्य उपयोगाय भवति इति, इत्युक्ते न कस्यापि उपयोगाय भवति। एषा दुग्धं ददाति चेदेव कस्यचित् उपयोगाय भवति। एतस्याः पूर्वजाः दोग्ध्रियः आसन्, दुग्धं ददति स्म इत्येतावता एषा धेनुः कस्यापि उपयोगाय न भवति। एषः श्लोकः सरलः एव अस्ति। एकक्षणम् आधे घंटे के बाद खाना दे रहे हैं? तो क्या चावल बना दो, खिचड़ी खाएंगे। हरि ओम्। क्षम्यतां, तत्र एवञ्च यः वस्तुतः गुणवान् अस्ति तादृशः एव सर्वदा पूज्यते, न तु गुणवतां कुले जातः, न केवलं गुणवतां कुले जातः। अतः स्वस्यापि गुणः अपेक्षितः इति एतेन श्लोकेन उच्यते। अनन्तरं स्वयं कुलकृतस्तस्मात् विचार्य त्यज्यतां मदः, गुणाधीनं कुलं ज्ञात्वा गुणेष्वाधीयतां मतिः। स्वयं कुलकृतः तस्मात् विचार्य त्यज्यतां मदः। कुलकृतः मदः, कुलविषये कृतः मदः, कुलकृतः मदः इत्युक्ते अस्मिन् कुले जातः अहम् इत्येवं रीत्या कुलकारणेन यः मदः कृतः तादृशः मदः त्यज्यताम्, विचार्य त्यज्यतां। विचार्य इत्युक्ते एतावत्पर्यन्तं ये विचाराः उक्ताः एतान् विचारान् कृत्वा मदः त्यज्यताम्। गुणाधीनं कुलं ज्ञात्वा गुणेषु आधीयतां मतिः। कुलं सर्वदापि गुणाधीनं भवति इति एतत् ज्ञात्वा गुणेषु मतिः आधीयताम्। आधीयताम् इत्युक्ते स्थाप्यताम् इत्यर्थः। एतदपि अत्यन्तं सरलमस्ति। आधीयते क्रियापदं किम् इति ज्ञायते खलु? दधाति इति यत् क्रियापदमस्ति तस्य कर्मणि रूपम्। दधाति इत्यस्य धीयते
इति कर्मणि रूपं भवति। आदधाति इति। अतः गुणेषु मतिः आधीयताम्। एवं रीत्या कुलविषये मदः त्यज्यताम्। तस्य वास्तविकः गुणः यः अस्ति तस्मिन् गुणे मतिः आधीयताम् इति। अनन्तरम् इदानीं शार्दूलविक्रीडितवृत्ते एकं श्लोकं वदति। मूलान्वेषणचिन्त्यमानमनिशं नास्त्येव पुंसां कुलं स्त्रीणां यत्र परम्परैव तनुते सन्तानतन्तुक्रमम् एतासां कृतकप्रपञ्चरचना लज्जावतीनां पुरः संसक्तस्मररूढगूढचरितं तत्त्वेन जानाति कः। मूलान्वेषणचिन्त्यमानमनिशं नास्त्येव पुंसां कुलम्। मूलान्वेषणचिन्त्यमानम् अनिशं नास्त्येव पुंसां कुलम् इत्युक्ते यदि कुलानाम् अथवा यस्य कस्यापि कुलस्य मूलान्वेषणं क्रियते, मूलान्वेषणं कृत्वा यदि चिन्त्यते, अनिशम् इत्युक्ते सर्वदा सर्वदा यदि कुलस्य मूलान्वेषणं कृत्वा यदि चिन्तनं क्रियते तर्हि नास्त्येव पुंसां कुलम्। पुंसाम् इत्युक्ते पुरुषाणाम् इति। अत्र पुनः यथा मया पूर्वम् उक्तं पुरुषाणाम् इत्युक्ते स्त्रीणाम् इत्यपि अर्थः भवति। पुंसां कुलम् इति नास्त्येव। एतस्य एतत् कुलम् इति वस्तुतः नास्ति। किमर्थं? स्त्रीणां यत्र परम्परैव तनुते सन्तानतन्तुक्रमम्। कस्यचित् सन्ततेः अथवा यस्य कस्यापि कुलस्य निर्णयः स्त्रीभिः क्रियते, न तु पुरुषैः। अतः सन्तानतन्तुक्रमं स्त्रीणां परम्परा एव तनुते। स्त्रीणां द्वारा एव तस्य कुलस्य वास्तविकं महत्त्वं भवति। इत्युक्ते तस्य कुलस्य मूलं किम् इत्युक्ते वस्तुतः तत्र स्त्रियः एव भवन्ति। एतासां कृतकप्रपञ्चरचना लज्जावतीनां पुरः। कृतकप्रपञ्चरचना लज्जावतीनाम् इति तासां स्त्रीणां विशेषणरूपेण अत्र उक्तम्। कृतकप्रपञ्चरचना लज्जावतीनाम्। कृतकप्रपञ्चरचनाद्वारा लज्जावतीनाम् अथवा तत्र कृतकरूपेण लज्जां याः प्रकटयन्ति तादृशीनाम् इत्युक्ते वस्तुतः लज्जावत्यः न, वस्तुतः शीलवत्यः अपि न, किन्तु कृतकरूपेण याः लज्जां प्रदर्शयन्ति तादृशीनाम् एतासां पुरः संसक्तस्मररूढगूढचरितं तत्त्वेन जानाति कः। एतासां पुरः इत्युक्ते पूर्वम् इत्यर्थः। अत्र पूर्वम् एतासां संसक्तस्मररूढगूढचरितं। स्मरः इत्युक्ते मन्मथः इत्युक्ते कामे कामवशीभूताः एताः किं पूर्वं किं कृतवत्यः इति एतासां गूढचरितं तत्त्वेन कः जानाति। तत्त्वेन इत्युक्ते वस्तुतः कः जानाति इत्युक्ते न कोऽपि जानाति इत्यर्थः। पुनः कुलस्य निर्णायिकाः भवन्ति स्त्रियः। पुंसां कुलम् इति कश्चन नास्ति, किञ्चित् नास्ति एव। पुनः एतासां स्त्रीणां तत्र मूलं चरितं कः तत्त्वेन जानाति इत्येतेन कारणेन कुलस्य विषये वृथा अभिमानः मास्तु इति अत्रापि तात्पर्यम्। अनन्तरम्
कुलाभिमानाभरणस्य माता पितामही वा प्रपितामही वा योषित् स्वभावेन यदि प्रदुष्टा तदेष दोषः कुलमूलघातः। कुलाभिमानाभरणस्य यदि कश्चित् कुलविषये विद्यमानम् अभिमानम् एव आभरणरूपेण धरति इत्युक्ते कुलाभिमानः एव तस्य आभरणम् इत्यस्य तात्पर्यं किम्? कुलमेव सर्वस्वं, कुलमेव मम प्रतिष्ठायाः विषयः इति यः चिन्तयति तादृशस्य माता पितामही वा प्रपितामही वा योषित् स्वभावेन यदि प्रदुष्टा, योषित् स्वभावेन इत्युक्ते सहजतया स्त्री स्वभावेन यदि प्रदुष्टा तर्हि तदेष दोषः कुलमूलघातः। सः दोषः एव कुलस्य मूलमेव घातयति, इत्युक्ते कुलस्य मूलमेव नाशयति। पुनः तात्पर्यं तदेव, तेन कारणेन कुलविषये अभिमानः मास्तु इति। एतावत्पर्यन्तम् इदानीं स्त्रीणां विषये एव उक्तम्, अग्रे इदानीं पुरुषाणां विषये अपि किञ्चित् वदति। इत्युक्ते वयम् अस्माकं प्राचीनाः ये सन्ति तेषां विषये बहु शृणुमः, तत्र बहवः महापुरुषाः अपि सन्ति। किन्तु तेषां महापुरुषाणां मूलं यदि पश्यामः तर्हि तत्र सर्वत्रापि एते दोषाः दृश्यन्ते इति सः एकैकम् उदाहरणम् इदानीं दर्शयति। तत्र एकम् उदाहरणमस्ति। सूर्यवंशे त्रिशङ्कुर्यः चण्डालोऽभून् महीपतिः दिलीपरघुरामाद्याः क्षितिपाः तत्कुलोद्भवाः। पूर्वं सूर्यवंशे त्रिशङ्कुः इति कश्चिदासीत्। सः वस्तुतः राजा आसीत्, किन्तु सः तत्पश्चात् चण्डालः सञ्जातः। दिलीपरघुरामाद्याः क्षितिपालाः तत्कुलोद्भवाः। वयं येषां महापुरुषाणां नामानि शृणुमः, दिलीपः, रघुः, रामः इत्यादयः, एते सर्वेपि त्रिशङ्कोः वंशे जाताः। किमर्थं? त्रिशङ्कुः सूर्यवंशीयः, तस्मिन्नेव वंशे त्रिशङ्कोः अनन्तरम् एते सर्वे जाताः। दिलीपः जातः, ततः परं दिलीपस्य पुत्रः रघुः, रघोः पुत्रः न, पुत्रस्य पुत्रस्य पुत्रः रामः इत्येवं रीत्या एते महापुरुषाः सर्वेपि दिलीपस्य कुले जाताः। किन्तु वस्तुतः सः त्रिशङ्कुः कः? शुद्धः क्षत्रियः नास्ति, अपि तु सः चण्डालः। इत्युक्ते वसिष्ठादीनां शापेन चण्डालत्वं प्राप्तवान् आसीत्। अतः तस्य कुले जाताः एते सर्वेपि कथम् उत्तमकुलीनाः भवन्ति? दिलीपः, रघुः, रामः एते सर्वे उत्तमकुलीनाः कथं भवन्ति इत्युक्ते एते सर्वेपि वस्तुतः श्रेष्ठाः। ते श्रेष्ठाः कथं सञ्जाताः? यस्मिन् कुले ते जाताः तस्य कुलस्य माहात्म्येन न, अपि तु स्वस्वभावेन, तेषां स्वीयः यः स्वभावः अस्ति तेन कारणेन ते श्रेष्ठाः सञ्जाताः, न तु कुलस्य कारणेन। किमर्थमित्युक्ते कुले तु पूर्वं यः आसीत् सः तु चण्डालः आसीत्, अतः एतेषां कुलम् उत्कृष्टम् इति वक्तुं न शक्यते इति अत्र वदन्नस्ति। अत्र एषः यदा एवं चिन्तनं करोति तदानीं कमपि न त्यजति एषः। अग्रे इतोपि अधिकं वयम् एतत् पश्यामः। ये ये महापुरुषाः सन्ति तानपि सः न त्यजति। इत्युक्ते एतस्य तात्पर्यं किम्? एतस्य कथनस्य तात्पर्यं किम् इत्युक्ते रामस्य अथवा दिलीपस्य अथवा रघोः निन्दनम् एतस्य तात्पर्यं न। वस्तुतः तेषां निन्दामपि एषः न कुर्वन् अस्ति। एषः किं वदन् अस्ति इत्युक्ते ते सर्वेपि
उत्तमकुले जाताः इति वक्तुं न शक्यते, तथापि ते महापुरुषाः इति। इत्युक्ते ते महापुरुषाः किमर्थम् उत्तमकुले जाताः इति कारणेन न, स्वप्रभावेण अथवा तेषां स्वीयः यः स्वभावः आसीत् तेन कारणेन ते महापुरुषाः सञ्जाताः। तेषामपि मूलं पश्यामः चेत् तथा समीचीनं मूलं नास्ति, दोषयुक्तमेव इति। उदाहरणम् इदानीं सूर्यवंशस्य उदाहरणम् उक्तवान्, अग्रे चन्द्रवंशस्य उदाहरणं वदति। भूभुजां सोमवंश्यानां यः पूर्वपुरुषो बुधः गुरुतल्पे स चन्द्रस्य जातो जगति विश्रुतः। चन्द्रवंशीयाः, चन्द्रवंशीयानां मूलपुरुषः कः? चन्द्रः एव। यथा सूर्यवंशीयानां मूलपुरुषः सूर्यः, तथैव चन्द्रवंशीयानां मूलपुरुषः चन्द्रः। चन्द्रवंशीयाः के? पाण्डवादयः। रामादयः सूर्यवंशीयाः, तथैव पाण्डवादयः चन्द्रवंशीयाः। तेषां मूलपुरुषः चन्द्रः। चन्द्रात् कथं वंशः अग्रे गतः इति चेत् चन्द्रस्य पुत्रः बुधः। सः बुधः कथं जातः? चन्द्रस्य गुरुतल्पे जातः बुधः। चन्द्रस्य गुरुः इत्युक्ते तत्र देवानां सर्वेषां गुरुः यः अस्ति बृहस्पतिः स एव। तस्य पत्नी तारा, तस्याः तल्पे इत्युक्ते तस्याः शय्यायां एषः बुधः जातः। इत्युक्ते चन्द्रः गुरुपत्न्याः सङ्गमं कृतवान्, ततः जातः एषः बुधः। तेषां वंशीयाः एते पाण्डवादयः, इत्युक्ते चन्द्रवंशीयाः इति ये प्रसिद्धाः ते, तेषां मूलं पश्यामः चेत् एतादृशमस्ति। अतः अत्रापि यदि वयं कुलस्य मूलं पश्यामः तर्हि उत्कृष्टं मूलं नास्ति, दोषयुक्तमेव मूलम्। तर्हि तस्मिन् वंशे जाताः एते कथं श्रेष्ठाः सञ्जाताः? तेषां स्वभावेनैव। पुनः अत्र सर्वत्रापि क्षेमेन्द्रः किं वक्तुम् इच्छति इत्युक्ते एते सर्वे वस्तुतः श्रेष्ठाः महात्मानः, किन्तु तेषां मूलं तु एतादृशम्, इत्युक्ते दुष्टं मूलम्। किन्तु दुष्टं एतेषां कुलस्य मूलं दुष्टम् इति कारणेन एते दुष्टाः न सन्ति, एते एतेषां प्रभावेण स्वसामर्थ्येन अथवा स्वस्वभावेन श्रेष्ठाः सञ्जाताः, गुणेन श्रेष्ठाः सञ्जाताः इति। अनन्तरं कन्यायाः तनयः कर्णः, क्षेत्रजाः पाण्डुनन्दनाः, सामान्यकुलचर्चाभिः किमन्याभिः प्रयोजनम्। एवं श्रेष्ठानां कुलं पश्यामः चेदेव वयम् एतादृशं दोषं पश्यामः। कन्यायाः तनयः कर्णः, कर्णः कः इति चेत् कन्यायाः तनयः, अतः एव कानीनः इत्युच्यते। न केवलं कर्णः, तत्र कर्ण इतोपि पूर्वतनं यदि स्वीकुर्मः तर्हि साक्षात् व्यासः, यः वेदव्यासः इति प्रसिद्धः, सः व्यासः अपि कन्यायाः तनयः एव, अतः व्यासः अपि कानीनः इत्युच्यते। इत्युक्ते तस्याः विवाहः तु न जातः आसीत्। यदा व्यासः जातः, पराशरात् यदा व्यासः जातः तदा तस्याः विवाहः न जातः आसीत्, सा तदानीं कन्या एव आसीत्। तेन कारणेन व्यासः कन्यायाः पुत्रः इति कारणेन सः कानीनः। कर्णस्तु कानीनः एव, कुन्त्याः विवाहात् पूर्वमेव सूर्यात् सञ्जातः कर्णः, अतः सोऽपि कानीनः। पाण्डवाः पाण्डुनन्दनाः क्षेत्रजाः, क्षेत्रजाः इत्युक्ते अन्यस्मात् पुरुषात् जाताः इति। क्षेत्रजाः इति शब्दस्य अर्थः अन्यस्मात् पुरुषात् जाताः। पश्यन्तु, तत्र कानीनः इत्यस्य अर्थः, क्षेत्रजः इत्यस्य अर्थः, तत्र अर्थभेदः कः इत्युक्ते
कानीनः इत्युक्ते इतोपि तस्याः विवाहः न जातः, तादृश्याः स्त्रियः जातः यः भवति सः कानीनः इत्युक्ते तत्रापि तत् जन्म यदस्ति तत् तथा उत्तमं जन्म नास्ति, दोषयुक्तं जन्म एव। द्वितीयं क्षेत्रजाः पाण्डवाः, क्षेत्रजाः इत्युक्ते तस्याः विवाहः तु जातः, किन्तु ये पुत्राः जाताः ते तस्याः पत्युः पुत्राः न, अपि तु अन्यस्मात् पुरुषात् जाताः। इत्युक्ते विवाहिता या स्त्री अस्ति तस्यां स्त्रियाम् अन्यस्मात् पुरुषात् जाताः क्षेत्रजाः इति उच्यन्ते। यस्याः विवाहः एव न जातः सा यदि कस्माचित् अपत्यं प्राप्नोति तर्हि तत् अपत्यम् अथवा सः पुत्रः कानीनः इति उच्यते। तत्र महाभारते वयं ये ये श्रेष्ठाः सन्ति तान् पश्यामः चेत् सर्वे तादृशाः एव। व्यासः कानीनः, कर्णः कानीनः, पाण्डवाः क्षेत्रजाः इति कारणेन पुनः तत्र स्वयं पाण्डुः, धृतराष्ट्रः, विदुरः एतेपि क्षेत्रजाः एव वस्तुतः, नियोगेन जाताः इति कारणेन एतेषां सर्वेषामपि जन्म दोषयुक्तमेव अस्ति। एतेषां महात्मनामेव, एतेषां श्रेष्ठपुरुषाणामेव यदि एतादृशी स्थितिः, सामान्यकुलचर्चाभिः किम् अन्याभिः प्रयोजनम्? अन्येषां कुलानां विषये चर्चां यदि कुर्मः तर्हि तेन किं प्रयोजनं? तत्र अस्माभिः चर्चा एव करणीया नास्ति इति तत्र महापुरुषाणां वंशमपि स्वीकृत्य तेषां वंशेपि दोषं दर्शयित्वा एतेन कारणेन कुलविषये वृथा अभिमानं मा कुर्वन्तु, तादृशम् अभिमानं त्यजन्तु इति अत्र क्षेमेन्द्रः वदन्नस्ति। अस्तु, अत्र सन्देहाः सन्ति चेत् पृच्छन्तु। नमस्ते महोदय। नमस्ते। संसक्तस्मररूढगूढ इति चरितम् इति अस्ति खलु, तत्र स्मर इत्यस्य अन्वयः कुत्र भवति इति न अवगतम्। संसक्तस्मररूढगूढचरितम्, संसक्तः यः स्मरः, संसक्तः यः मन्मथः, तस्मिन् मन्मथे रूढं यत् गूढं चरितं, स्मरे रूढं स्मररूढम् इति। तत्र रूढम् इत्यत्रैव अन्वयः, सप्तमी तत्पुरुषः करणीयः। मन्मथे रूढं यत् तासां गूढं चरितम् इत्येवम् अन्वयः। अस्तु। अन्ये केऽपि प्रष्टुमिच्छन्ति वा? राधा भगिनी, कोऽपि प्रश्नः अस्ति वा? नास्ति भगिनि, नास्ति।
धन्यवादः। प्रश्नाः न सन्ति चेत् समापयितुं शक्नुमः। अस्तु महोदय। धन्यवादः महोदय। शान्तिमन्त्रम् उक्त्वा समापयामः। अस्तु। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। धन्यवादः। धन्यवादः शुभरात्रि। महोदय। शुभरात्रि। शुभरात्रि। शुभरात्रिः।